श्रीगोप्यवूचुः जयति तेऽधिकम् जन्मना व्रजः श्रयत इन्दिरा शश्वदत्रैः दयितदृश्यता दिक्षु तावकाः त्वयि धृतासवः त्वां विचिन्वते शरदुदाशये साधुजातसः सरसिजोदरा श्रीमुषादृशा सुरतनाथते अशुल्कदासिका वरद निघ्नतो नेह किं वधः विषजलाप्यया व्यालराक्षसात् वर्षमारुतात् वैद्युतानलात् वृषमयात्मजात् विश्वतो भयात् वृषभते वयं रक्षितामुहुः न खलु गोपिका नन्दनो भवात् अखिलदेहिनाम् अन्तरात्मदृक् विखनसार्थितो विश्वमुक्तये सखमुदेयिमान् सात्वताङ्गुले विरचिताभयम् वृष्णिधुर्यते चरणमीयुषाम् संसृतेर्भयात् करसरोरुहम् कान्तकामदम् शिरसि देहिनः श्रीकरग्रहम् व्रजजनार्तिहन् वीरयोषिता निजजनस्मय ध्वंसनस्मिता भज सखे भव किङ्करीस्मनो जलरुहाननम् चारुदर्शया प्रणतदेहिनाम् पापकर्षणम् तृणचरानुगम् श्रीनिकेतनम् फणिपनार्पितम् ते पदाम्बुजम् कृणुकुचेषुरः कृन्धिवृक्षयम् मधुरया गिरा वल्गुवाक्यया बुधमनोज्ञया पुष्करेक्षणा विधिकरीरिमा वीरमुह्यति अधरसीधुना आप्याययस्वनः।